कल्पना सुन्दरी वेतालकथा साहाय्यकार्यकरणम् एव जीवनस्य लक्ष्यमन्यमानः त्रिविक्रमः पुनरपि वृक्षस्य समीपं गतवान्। वृक्षम् आरुह्य शाखायां लम्बमानं शवं स्कन्धे आरोप्य अधः आगतवान्। ततः मौनं श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, अस्मिन् भयङ्करे अन्धकारे श्मशाने क्षुद्रजीविनः सञ्चरन्ति। एतादृशस्थले भवान् यत् कष्टम् अनुभवन् अस्ति तद्दृष्टवतः मम मनसि करुणा उत्पन्ना भवति। तेनैव सह कञ्चन संशयः अपि उत्पद्यते। सः च अस्मिन् जगति स्थितेषु मानवेषु सर्वरीत्या अत्युन्नतिस्थितिं प्राप्तवान् अद्वितीयः स्थितप्रज्ञः स्यात् वा भवान् इति। तत् आस्तां तावत् अपूर्वः अलौकिकः अनुभवः कदाचित् मानवेषु दुःखं जनयति। उदाहरणार्थम् अहं देवसिंहनामकस्य युवकस्य कथां श्रावयामि, श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। पूर्वं कस्मिंश्चित् देशे देवशर्मा नाम कश्चित् युवकः आसीत्। सः राजवंशीयः सुन्दरः च आसीत्। विवाहवयः जातं चेदपि सः यां कामपि कन्यां न अङ्गीकरोति स्म, यतः तस्य मनसि कस्याचित् सुन्दर्याः कल्पना आसीत्। तादृश्याः सुन्दर्याः अन्वेषणं सः करोति स्म। हिमालयपर्वतप्रान्ते विद्यमानं सरोवरं स्नानार्थं काश्चित् गन्धर्वकन्याः आगच्छन्ति इति देवशर्मा श्रुतवान् आसीत्। मार्गमध्ये अरण्ये क्रूरप्राणिनः सन्ति इति कारणतः केऽपि तत्र न गच्छन्ति स्म। परन्तु देवशर्मा प्राणापायम् अपि अविगणय्य कल्पनासुन्दरीम् अन्विषन् सरोवरस्य समीपम् आगतवान्। तच्च सरोवरं कस्यचित् गन्धर्वराजस्य आसीत्। सरोवरं प्रति तस्य पुत्र्यः जलक्रीडार्थम् आगच्छन्ति स्म। तासु मनोरमानामिकां गन्धर्वकन्यां देवशर्मा दृष्टवान्। तस्याः दर्शनस्य अनुक्षणमेव देवशर्मा चिन्तितवान् यत् एषा एव मम कल्पना सुन्दरी इति। तस्याः समीपं गत्वा देवशर्मा स्वमनोभिलाषं वक्तुं यावत् उद्युक्तः अभवत्, तावता सा सरोवरे निमग्ना सती अदृश्या अभवत्। परन्तु देवशर्मा एतेन अल्पाम् अपि निराशाम् अप्राप्नुवन् सरोवरसमीपे एव स्थितवान्। एकमासानन्तरं मनोरमा पुनः तेन दृष्टा। इदानीं सः एकस्य वृक्षस्य पृष्ठतः निलीय तिष्ठन्, यदा सा समीपम् आगता तदा हठात् तस्याः हस्तं गृहीतवान्। परन्तु मनोरमा कथाञ्चित् देवशर्मतः आत्मनः विमोचनं संसाध्य ततः सरोवरे अदृश्या अभवत्। यदा ताम् अनुसृत्य गतः देवशर्मा सरोवरस्य अन्तः गन्तुम् उद्युक्तः तदा तिष्ठतु इति गम्भीरस्वरः कश्चन श्रुतः। अनन्तरक्षणे गन्धर्वराजः तिसृभिः स्वपुत्रीभिः सह सरोवरात् बहिः आगतवान्। ताः तिस्रः अपि दर्शनेन समनानरूपिण्यः आसन्। सः गन्धर्वराजः देवशर्माणम् उक्तवान्, एताः तिस्रः अपि मम पुत्र्यः एव। एतासु यस्यां भवतः अनुरागः अस्ति तां यदि भवान् अभिज्ञातुं शक्नुयात् तर्हि अहं तां भवेत् दास्यामि इति। देवशर्मा तिस्रः अपि तदेकदृष्ट्या वीक्षितवान्। एतासु स्त्रीषु पूर्वं का दृष्टा इति तेन सर्वथा न अवगतम्। तावती काले तस्य मनसि कश्चन उपायः स्फुरितः। गुल्मान्तरितः अहम् एतासु कस्याचित् हस्तं गृहीतवान् आसम्। मम ग्रहणं दृढम् आसीत्। यद्यपि सा तदा मम ग्रहणात् आत्मानं विमोच्य गतवती, तथापि तस्याः हस्ते इदानीम् अपि ग्रहणसूचकं चिह्नं किमपि स्यात् एव। हस्ते तत् ग्रहणचिह्नम् अभिज्ञातं चेत् मदनुरागपात्रीभूता अभिज्ञाता भविष्यति इति सः चिन्तितवान्। अतः सः एकैकस्याः अपि हस्तं परिशीलितवान्। तासु एकस्याः हस्तस्य चर्म किञ्चित् रक्तवर्णं सत् कान्तिहीनम् आसीत्। तदा देवशर्मा अनुरागपात्रभूतां तां कन्यां गन्धर्वराजाय दर्शितवान्।
तदा गन्धर्वराजः सन्तोषेण भवान् सम्यक् मनोरमायाः अभिज्ञानं प्राप्तवान्। मनोरमायाः अपि भवान् प्रियः एव, अतः भवतोः विवाहः अनुमन्यते मया। परन्तु एकः नियमः यत् सर्वदा एतस्याः विषये भवान् शान्तः एव भवेत्। यदा कदाचित् अपि एतस्य नियमस्य भङ्गः न भवेत्। कदाचित् भवान् कोपं कृत्वा एतां त्रिवारं ताडयिष्यति चेत् एषा भवन्तं त्यक्त्वा गन्धर्वलोकम् आगमिष्यति। यावत् भवान् नियमं पालयिष्यति तावत् मनोरमा भवतः समीपे स्थास्यति। इति उक्त्वा मनोरमां तत्रैव त्यक्त्वा द्वाभ्यां पुत्रीभ्यां सह ततः अदृश्यः अभवत्। लज्जया शिरः अवनमय्य स्थितवतीं मनोरमां तत्रैव गन्धर्वविधिना परिणीय स्वनगरम् आनीतवान् देवशर्मा। केषाञ्चित् दिनानाम् अनन्तरं देवशर्मा स्वपत्न्या सह आत्मीयस्य मित्रस्य गृहं गतवान्। मित्रस्य पुत्रस्य नामकरणदिनम् आसीत् तत्। सर्वे बान्धवाः तत्र आगताः आसन्। देवशर्मा आत्मना आनीतम् उपायनं शिशवे दत्तवान्। ततः सः शिशुम् उन्नीय पत्न्यौ दातुम् उद्युक्तः। तदा मनोरमा शिशुम् अपेक्षया पश्यन्ती वेगेन ततः निर्गतवती। तत्र्याः सर्वे जनाः देवशर्मा च तस्याः एतं व्यवहारं दृष्ट्वा नितराम् आश्चर्यचकिताः। गृहं प्रति आगमनानन्तरं देवशर्मा कोपेन पत्नीं पृष्टवान्, मम मित्रस्य गृहे भवती शिशुं दृष्ट्वा किमर्थं तथा कृतवती इति। तं शिशुम् उन्नेतुम् अहं न इष्टवती इति उक्तवती मनोरमा। तदा देवशर्मा पृष्टवान्, तदेव अहं पृच्छन् अस्मि, किमर्थं तथा कृतवती इति। कारणं तु न वदामि इति उक्तवती मनोरमा। अनुक्षणमेव देवशर्मा तां कपोले ताडितवान्। तदा मनोरमायाः नेत्राभ्याम् अश्रूणि पतितानि। रुदती एव सा पतिं देवशर्माणम् उक्तवती, तं शिशुं दृष्ट्वा अहं ज्ञातवती यत् सः शिशुः यदा ज्येष्ठः भविष्यति तदा बहुजनानां हननं करिष्यति इति। तादृशम् अहं स्पष्टं न इष्टवती। अतः भवान् कोपेन मां ताडितवान्। एतत् प्रथमं ताडनम् इति। देवशर्मा स्वदोषं ज्ञातवान्। इतः परं जागरूकतया व्यवहारणीयम् इति सः निश्चितवान्। तदनुगुणम् एव व्यवहारम् आरब्धवान् च। एतस्याः घटनायाः मासात् अनन्तरं नगरपालकस्य पुत्र्याः विवाहनिमित्तं देवशर्मा मनोरमा च गतवन्तौ। नगरपालकः द्वौ अपि आदराभिमानेन आहूय कल्याणमण्डपसमीपं नीतवान्। यदा वरः वध्वाः कण्ठे माङ्गल्यसूत्रं बन्धुम् उद्युक्तः तदा मनोरमा उच्चध्वनिना रोदनम् आरब्धवती। तत्र सम्मिलिताः सर्वे जनाः तां कुतूहलेन दृष्टवन्तः। तदा देवशर्मा लज्जाम् अनुभवन् मृदुस्वरेण पत्नीं पृष्टवान्, किमर्थं रोदनं करोति भवती इति। किं वदामि, तौ वधूवरौ वैरिणौ। विवाहानन्तरं तौ मिलित्वा न जीविष्यतः, सर्वदा कलहं करिष्यतः। एतयोः जीवनं यातनामयं भविष्यति इति उक्त्वा मनोरमा रोदनम् अवरोधं प्रयत्नं कृतवती। तस्याः वचनं श्रुत्वा कश्चित् पार्श्वे विद्यमानम् अपरम् उक्तवान्, पश्यतु, पत्न्याः नियन्त्रणं कर्तुं पतिः असमर्थः इति। तत् वचनं श्रुत्वा देवशर्मा कोपेन मनोरमायाः भुजं कम्पयन्, भवत्याः रोदनं स्थगयतु इति उक्तवान्। तदा मनोरमा व्यथाम् अनुभवति। पश्यतु, भवान् द्वितीयवारं मां तर्जनम् अस्ति, एतद् भवान् स्मरतु इति उक्त्वा वेगेन ततः निर्गतवती। एतदनन्तरं देवशर्मा अधिकजागरूकतया पत्नीं पश्यन् आसीत्। कस्याचित् अपि परिस्थितौ सः पत्नीं विहाय न भवति स्म। केषाञ्चित् दिनानाम् अनन्तरं देवशर्मणः पितृव्यस्य पुत्रः मृतः। तदा देवशर्मा मनोरमा च तत्र गतवन्तौ। यः मृतः तस्य पत्नी उच्चध्वनिना रोदनं कुर्वती आसीत्। तद्दृष्ट्वा अन्ये मनसि एव दुःखम् अनुभवन्ति स्म। तस्यां दुःखपरिस्थित्यां मनोरमा उच्चैः हसितवती। सर्वे तां विचित्रदृष्ट्या दृष्टवन्तः।
तदा देवशर्मा मन्दस्वरेण तां सूचितवान्, एवं मा हसतु, सर्वे रोदनं कुर्वन्तः सन्ति इति। तथापि सा हासस्य निग्रहणं कर्तुं न शक्तवती। एतद् दृष्ट्वा नितरां खिन्नः देवशर्मा कोपेन तां ताडितवान्। अनुक्षणमेव मनोरमा रोदनं स्थगयित्वा यः मृतः सः अदृष्टवान्, यतः एतावति काले एव सः चक्रवर्तिनः पुत्रः सन् पुनर्जन्म प्राप्तवान् अस्ति। तज्ज्ञात्वा एते सर्वे रोदनं कुर्वन्तः सन्ति, अतः मम हासः आगतः। तद्भवतु नाम। भवान् तु इदानीं मम पितुः वचनस्य भङ्गं कृतवान्, अतः भवता सह न जीवामि इति देवशर्माणम् उक्त्वा ततः प्रस्थितवती। ताम् अवरोधं देवशर्मा प्रयत्नमेव न कृतवान्, तथा एव निर्लिप्तः सन् स्थितवान् आसीत्। वेतालः एवं कथां समाप्य, हे राजन्, अत्र यत् प्रवृत्तं तस्मिन् मम बहवः संशयाः सन्ति। देवशर्मा किमर्थं गन्धर्वराजस्य वचनम् उल्लङ्घितवान्? येन केनचित् वा कारणेन यदि त्रिवारं भवता ताड्येत तर्हि एषा भवन्तं त्यक्त्वा गमिष्यति इति गन्धर्वराजेन उक्तम् आसीत्। एतत् वचनं सम्यक् स्मरति स्म देवशर्मा। तथापि सः तां त्रिषु सन्दर्भेषु ताडितवान्। किम् एतत् बुद्ध्या कृतम् उत कोपवशात्? किमर्थं सः मनोरमायै गमनार्थम् अवकाशं दत्तवान्? तस्याः विद्यमाना प्रीतिः न्यूना जाता किम्? मनोरमा अपि देवशर्माणि अनुरागवती आसीत्। तथापि सा किमर्थं देवशर्मणः त्यागे मतिं कृतवती? किम् अविवेकिनी सा? यदि एतेषां सन्देहानाम् उत्तरं भवान् जानन् अपि न वदेत्, तर्हि भवतः शिरः सहस्रधा भग्नं भविष्यति इति अवदत्। तदा त्रिविक्रमः उक्तवान्, मानवगन्धर्वयोः मध्ये यः विवाहः प्रचलति सः धर्मविरुद्धः अस्ति। देवशर्मणः मनोरमायां विद्यमाना प्रीतिः न्यूना न जाता, परन्तु सः स्वस्य मानवस्वभावं परिवर्तयितुं न शक्तवान्। तथा च मनोरमायाः मनस्तत्त्वमपि न परिवर्तितम्। तयोः द्वयोः स्वभावे विद्यमानः भेदः तयोः व्यवहारेण ज्ञातः। देवधर्मं मानवः आचरितुं न शक्नोति। सः सङ्घजीवी। केवलं स्त्रीषु विद्यमानया प्रीत्या मानवजीवनस्य परिपूर्णता न भवति। देवशर्मा यदा पत्नीं त्रिवारं ताडितवान् तदा समकालीनाः सङ्घजीविनः किं चिन्तयन्ति इति चिन्तितवान्, न तु मनोरमायाः पितुः नियमं स्मृतवान्। तथा च मनोरमा स्वस्मिन् विद्यमानया असाधारण्यशक्त्या अन्येषां भविष्यं ज्ञात्वा स्वेच्छया व्यवहृतवती। मानवानाम् आचारविचारविषये न सा चिन्तितवती एव। एतादृशं सूक्ष्मविचारं देवशर्मा ज्ञात्वा तस्यां विद्यमानां प्रीतिं न्यूनीकृतवान्। अपि च सा कदाचित् स्वस्मात् दूरं गमिष्यति इति कठोरसत्यं सः अनुभवबलात् ज्ञातवान् आसीत् एव। अपि च सा कदाचित् स्वस्मात् दूरं गमिष्यति इति कठोरसत्यं सः अनुभवबलात् ज्ञातवान् आसीत् एव। अतः एव सः मनोरमायाः गमनं न अवरुद्धवान् इति। एतं वदतः राज्ञः मौनभङ्गः यदा जातः तदा शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा यथा पूर्वं वृक्षस्य शाखाम् अवलम्बितवान्। समाप्तः।